श्रीगणेशाय नमः। अथ श्री पापप्रशमन स्तोत्र। पुलस्त्य उवाच। नमस्तेस्तु जगन्नाथ देवदेव नमोऽस्तु ते। वासुदेव नमस्तेस्तु बहुरूप नमोऽस्तु ते। एकशृङ्ग नमस्तुभ्यां नमस्तुभ्यं वृषाकपे। श्रीनिवास नमस्तेस्तु नमस्ते भूतभावना। विश्वक्सेन नमस्तुभ्यां नारायण नमोऽस्तु ते। ध्रुवध्वज नमस्तेस्तु सत्यध्वज नमोऽस्तु ते। यज्ञध्वज नमस्तुभ्यां धर्मध्वज नमोऽस्तु ते। तालध्वज नमस्तेस्तु नमस्ते गरुडध्वज। वरेण्य विष्णो वैकुण्ठ नमस्ते पुरुषोत्तम। नमो जयन्त विजय जयानन्तापराजित। कृतावर्त महावर्त महादेव नमोऽस्तु ते। अनाद्याद्यन्तमध्यान्त नमस्ते पद्मजाप्रिय। पुरञ्जय नमस्तुभ्यां शत्रुञ्जय नमोऽस्तु ते। शुभञ्जय नमस्तेस्तु नमस्तेस्तु धनञ्जय। सृष्टिगर्भ नमस्तुभ्यां शुचिस्रवः पृथुस्रवः। नमो हिरण्यगर्भाय पद्मगर्भाय ते नमः। नमः कमलनेत्राय कालनेत्राय ते नमः। कालनाभ नमस्तुभ्यां महानाभ नमो नमः। वृष्टिमूल महामूल मूलावास नमोऽस्तु ते। धर्मावास जलावास श्रीनिवास नमोऽस्तु ते। धर्माध्यक्ष प्रजाध्यक्ष लोकाध्यक्ष नमो नमः। सेनाध्यक्ष नमस्तुभ्यां कालाध्यक्ष नमोऽस्तु ते। गदाधर श्रुतिधर चक्रधारिण श्रियोधर। वनमालाधर हरे नमस्ते धरणीधर। अर्चिषेण महासेन नमस्तेस्तु पुरुष्टुत। बहुरूप महाकल्प नमस्ते कल्पनामुख। सर्वात्मन् सर्वग विभो विरिञ्चे श्वेतकेशव। नीलरक्त महानील अनिरुद्ध नमोऽस्तु ते। द्वादशात्मक कालात्मन् सामात्मन् परमात्मक। व्योमकात्मक सुब्रह्मन् भूतात्मक नमोऽस्तु ते। हरिकेश महाकेश गुडाकेश नमोऽस्तु ते। मुञ्जकेश हृषीकेश सर्वनाथ नमोऽस्तु ते। सूक्ष्मस्थूल महास्थूल महासूक्ष्मशुभङ्कर। श्वेतपीताम्बरधर नीलवास नमोऽस्तु ते। कुशेशय नमस्तेस्तु पद्मेक्षय जलेशय। गोविन्दप्रीतिकर्ता च हंसपीताम्बरप्रिय। अधोक्षज नमस्तुभ्यां क्षीरध्वज जनार्दन। वामनाय नमस्तेस्तु। नमस्ते मधुसूदन। सहस्रशीर्षाय नमो ब्रह्मशीर्षाय ते नमः। नमः सहस्रनेत्राय सोमसूर्यानलेक्षण। नमश्चाथर्वशिरसे महाशीर्षाय ते नमः। नमस्ते धर्मनेत्राय महानेत्राय ते नमः। नमः सहस्रपादाय सहस्रभुजमन्यवे। नमो यज्ञवराहाय महारूपाय ते नमः। नमस्ते विश्वदेवाय विश्वात्मन् विश्वसंभव। विश्वरूप नमस्तेस्तु त्वत्तो विश्वमभूदिदा। न्यग्रोधस्त्वं महाशाखस्त्वं मूलकुसुमार्चितः। स्कन्धपत्राङ्कुरलता पल्लवाय नमोऽस्तु ते। मूलं ते ब्राह्मणा ब्रह्मन् स्कन्धस्ते क्षत्रियाः प्रभो। वैश्याः शाखादलं शूद्रा वनस्पते नमोऽस्तु ते। ब्राह्मणाः साग्नयो वक्राः दोर्दण्डाः सायुधा नृपाः। पार्श्वाद्विशश्चोरुयुगात् जाताः शूद्राश्च पादतः। नेत्राद्भानुरभूत्तुभ्यां पद्भ्यां भूः श्रोत्रयोर्दिशः। नाभ्याह्यभूदन्तरिक्षं शशाङ्को मनसस्तव। प्राणाद्वायुः समभवत् कामाद्ब्रह्म पितामहः। क्रोधात्त्रिनयनो रुद्रः शीर्ष्णोर्द्योः समवर्तत। इन्द्राग्निवदनात्तुभ्यां पशवो मलसंभवाः। ओषध्यो रोमसम्भूता विराजस्त्वं नमोऽस्तु ते। पुष्पहास नमस्तेस्तु महाहास नमोऽस्तु ते। ओंकारस्त्वं वषट्कारो वौषटं त्वं च स्वधा सुधा। स्वाहाकार नमस्तुभ्यां हन्तकार नमोऽस्तु ते। सर्वाकार निराकार वेदाकार नमोऽस्तु ते। त्वं हि वेदमयो देवः सर्वदेवमयस्तथा। सर्वतीर्थमयश्चैव सर्वयज्ञमयस्तथा। नमस्ते यज्ञपुरुष यज्ञभागभुजे नमः। नमः सहस्रधाराय शतधाराय ते नमः। भूर्भुवः स्वः स्वरूपाय गोदायामृतदायिने। सुवर्णब्रह्मदात्रे च सर्वदात्रे च ते नमः। ब्रह्मेशाय नमस्तुभ्यां ब्रह्मदे ब्रह्मरूपधृक्। परब्रह्म नमस्तेस्तु शब्दब्रह्म नमोऽस्तु ते। विद्यास्त्वं वेद्यरूपस्त्वं वेदनीयस्त्वमेव च। बुद्धिस्त्वमपि बोध्यश्च बोधस्त्वं च नमोऽस्तु ते। होता होमश्च हव्यं च हूयमानश्च हव्यवाट्। पाता पोता च पूतश्च पावनीयश्च ॐ नमः। हन्ता च हन्यमानश्च ह्रियमाणस्त्वमेव च हर्ता नेता च नीतिश्च पूज्योऽग्र्यो विश्वधार्यसि सृक्स्रुवौ परधामासि कपालो लूखलोरणिः यज्ञपात्रारणेयस्त्वम् एकधा बहुधा त्रिधा यज्ञस्त्वं यजमानस्त्वम् ईद्यस्त्वमसि याजकः ज्ञाता ज्ञेयस्तथा ज्ञानं ध्येयो ध्यातासि चेश्वरः ध्यानयोगश्च योगी च गतिर्मोक्षो धृतिः सुखं योगाङ्गानि त्वमीशानः सर्वगस्त्वं नमोऽस्तु ते। ब्रह्मा होता तथोद्गाता सामयूपोऽथ दक्षिणा दीक्षा त्वं त्वं पुरोडासस्त्वं पशुः पशुवाह्यसि गुह्यो धाता च परमः शिवो नारायणस्तथा महाजनो निर्यनः सहस्रार्केन्दुरूपवान् द्वादशारोऽथ षण्णाभिस्त्रिव्यूहो द्वियुगस्तथा कालचक्रो भवानीशो नमस्ते पुरुषोत्तम पराक्रमो विक्रमस्त्वं हयग्रीवो हरीश्वरः नरेश्वरोऽथ ब्रह्मेशः सूर्येशस्त्वं नमोऽस्तु ते। अश्ववक्रो महामेधाः शम्भुः शुक्रः प्रभञ्जनः मित्रावरुणमूर्तिस्त्वम् अमूर्तिरनघः परः प्राग्वंशकायो भूतादिर्महाभूतोच्युतो द्विजः त्वमूर्ध्वकर्ता ऊर्ध्वश्च ऊर्ध्वरेता नमोऽस्तु ते। महापातकहा त्वं च उपपातकहा तथा अनीशः सर्वपापेभ्यस्त्वामहं शरणं गतः। इत्येतत्परमं स्तोत्रं सर्वपापप्रमोचनं महेश्वरेण कथितं वाराणस्यां पुरा मुने। केशवस्याग्रतो गत्वा स्नात्वा तीर्थे सितोदके उपशान्तस्तथा जातो रुद्रः पापवशात्ततः। एतत्पवित्रं त्रिपुरघ्नभाषितं पठन्नरो विष्णुपरो महर्षे विमुक्तपापो ह्युपशान्तमूर्तिः सम्पूज्यते देववरैः प्रसिद्धैः। श्रीविष्णुदेवार्पणमस्तु। नमस्तेस्तु जगन्नाथ देवदेव नमोऽस्तु ते। वासुदेव नमस्तेस्तु बहुरूप नमोऽस्तु ते। एकशृङ्ग नमस्तुभ्यां नमस्तुभ्यं वृषाकपे। श्रीनिवास नमस्तेस्तु नमस्ते भूतभावन। विश्वक्सेन नमस्तुभ्यं नारायण नमोऽस्तु ते। ध्रुवध्वज नमस्तेस्तु सत्यध्वज नमोऽस्तु ते। यज्ञध्वज नमस्तुभ्यं धर्मध्वज नमोऽस्तु ते। तालध्वज नमस्तेस्तु नमस्ते गरुडध्वज। वरेण्य विष्णो वैकुण्ठ नमस्ते पुरुषोत्तम। नमो जयन्त विजय जयानन्तापराजित। कृतावर्त महावर्त महादेव नमोऽस्तु ते। अनाद्याद्यन्तमध्यान्त नमस्ते पद्मजाप्रिय। पुरञ्जय नमस्तुभ्यं शत्रुञ्जय नमोऽस्तु ते। शुभञ्जय नमस्तेस्तु नमस्तेस्तु धनञ्जय। सृष्टिगर्भ नमस्तुभ्यं शुचिस्रवः पृथुस्रवः। नमो हिरण्यगर्भाय पद्मगर्भाय ते नमः। नमः कमलनेत्राय कालनेत्राय ते नमः। कालनाभ नमस्तुभ्यं महानाभ नमो नमः। वृष्टिमूल महामूल मूलावास नमोऽस्तु ते। धर्मावास जलावास श्रीनिवास नमोऽस्तु ते। धर्माध्यक्ष प्रजाध्यक्ष लोकाध्यक्ष नमो नमः। सेनाध्यक्ष नमस्तुभ्यं कालाध्यक्ष नमोऽस्तु ते। गदाधर श्रुतिधर चक्रधारिण श्रियोधर वनमालाधर हरे नमस्ते धरणीधर। अर्चिषेण महासेन नमस्तेस्तु पुरुष्टुत। बहुरूप महाकल्प नमस्ते कल्पनामुख। सर्वात्मन् सर्वग विभो विरिञ्चे श्वेतकेशव। नीलरक्त महानील अनिरुद्ध नमोऽस्तु ते। द्वादशात्मक कालात्मन् सामात्मन् परमात्मक व्योमकात्मक सुब्रह्मन् भूतात्मक नमोऽस्तु ते। हरिकेश महाकेश गुडाकेश नमोऽस्तु ते। मुञ्जकेश हृषीकेश सर्वनाथ नमोऽस्तु ते। सूक्ष्मस्थूल महास्थूल महासूक्ष्मशुभङ्कर श्वेतपीताम्बरधर नीलवास नमोऽस्तु ते। कुशेशय नमस्तेस्तु पद्मेक्षय जलेशय गोविन्दप्रीतिकर्ता च हंसपीताम्बरप्रिय। अधोक्षज नमस्तुभ्यं क्षीरध्वज जनार्दन। वामनाय नमस्तेस्तु नमस्ते मधुसूदन। सहस्रशीर्षाय नमो ब्रह्मशीर्षाय ते नमः। नमः सहस्रनेत्राय सोमसूर्यानलेक्षण। नमश्चाथर्वशिरसे महाशीर्षाय ते नमः। नमस्ते धर्मनेत्राय महानेत्राय ते नमः। नमः सहस्रपादाय सहस्रभुजमन्यवे। नमो यज्ञवराहाय महारूपाय ते नमः। नमस्ते विश्वदेवाय विश्वात्मन् विश्वसंभव। विश्वरूप नमस्तेस्तु त्वत्तो विश्वमभूदिदां। न्यग्रोधस्त्वं महाशाखस्त्वं मूलकुसुमार्चितः। स्कन्धपत्राङ्कुरलता पल्लवाय नमोऽस्तु ते। मूलं ते ब्राह्मणा ब्रह्मन् स्कन्धस्ते क्षत्रियाः प्रभो वैश्याः शाखादलं शूद्रा वनस्पते नमोऽस्तु ते। ब्राह्मणाः साग्नयो वक्राः दोर्दण्डाः सायुधा नृपाः पार्श्वाद्विशश्चोरुयुगात् जाताः शूद्राश्च पादतः। नेत्राद्भानुरभूत्तुभ्यां पद्भ्यां भूः श्रोत्रयोर्दिशः नाभ्या ह्यभूदन्तरिक्षं शशाङ्को मनसस्तव। प्राणाद्वायुः समभवत् कामाद्ब्रह्म पितामहः। क्रोधात्त्रिनयनो रुद्रः शीर्ष्णोर्द्योः समवर्तत। इन्द्राग्निवदनात्तुभ्यां पशवो मलसम्भवाः ओषध्यो रोमसम्भूता विराजस्त्वं नमोऽस्तु ते। पुष्पहास नमस्तेस्तु महाहास नमोऽस्तु ते। ओंकारस्त्वं वषट्कारो वौषटं त्वं च स्वधा सुधा। स्वाहाकार नमस्तुभ्यां हन्तकार नमोऽस्तु ते। सर्वाकार निराकार वेदाकार नमोऽस्तु ते। त्वं हि वेदमयो देवः सर्वदेवमयस्तथा सर्वतीर्थमयश्चैव सर्वयज्ञमयस्तथा। नमस्ते यज्ञपुरुष यज्ञभागभुजे नमः। नमः सहस्रधाराय शतधाराय ते नमः। भूर्भुवः स्वः स्वरूपाय गोदायामृतदायिने सुवर्णब्रह्मदात्रे च सर्वदात्रे च ते नमः। ब्रह्मेशाय नमस्तुभ्यां ब्रह्मदे ब्रह्मरूपधृक् परब्रह्म नमस्तेस्तु। शब्दब्रह्म नमोऽस्तु ते। विद्यास्त्वं वेद्यरूपस्त्वं वेदनीयस्त्वमेव च बोद्धिस्त्वमपि बोध्यश्च बोधस्त्वं च नमोऽस्तु ते। होता होमश्च हव्यं च हूयमानश्च हव्यवाट् पाता पोता च पूतश्च पावनीयश्च ॐ नमः। हन्ता च हन्यमानश्च ह्रियमाणस्त्वमेव च हर्ता नेता च नीतिश्च पूज्योऽग्र्यो विश्वधार्यसि। सृक्स्रुवौ परधामासि कपालो लूखलोरणिः यज्ञपात्रारणेयस्त्वम् एकधा बहुधा त्रिधा। यज्ञस्त्वं यजमानस्त्वम् ईद्यस्त्वमसि याजकः। ज्ञाता ज्ञेयस्तथा ज्ञानं ध्येयो ध्यातासि चेश्वरः। ध्यानयोगश्च योगी च गतिर्मोक्षो धृतिः सुखां। योगाङ्गानि त्वमीशानः सर्वगस्त्वं नमोऽस्तु ते। ब्रह्मा होता तथोद्गाता सामयूपोऽथ दक्षिणा। दीक्षा त्वं त्वं पुरोडाशस्त्वं पशुः पशुवाह्यसि। गुह्यो धाता च परमः शिवो नारायणस्तथा। महाजनो निर्यनः सहस्रार्केन्दुरूपवान्। द्वादशारोऽथ षण्णाभिस्त्रिव्यूहो द्वियुगस्तथा। कालचक्रो भवानीशो नमस्ते पुरुषोत्तम। पराक्रमो विक्रमस्त्वं हयग्रीवो हरीश्वरः। नरेश्वरोऽथ ब्रह्मेशः सूर्येशस्त्वं नमोऽस्तु ते। अश्ववक्रो महामेधाः शम्भुः शुक्रः प्रभञ्जनः। मित्रावरुणमूर्तिस्त्वम् अमूर्तिरनघः परः। प्राग्वंशकायो भूतादिर्महाभूतोच्युतो द्विजः। त्वमूर्ध्वकर्ता ऊर्ध्वश्च ऊर्ध्वरेता नमोऽस्तु ते। महापातकः त्वं च उपपातकः तथा। अनीशः सर्वपापेभ्यस्त्वामहं शरणं गतः। इत्येतत्परमं स्तोत्रं सर्वपापप्रमोचनं महेश्वरेण कथितं वाराणस्यां पुरा मुने। केशवस्याग्रतो गत्वा स्नात्वा तीर्थे सितोदके। उपशान्तस्तथा जातो रुद्रः पापवशात्ततः। एतत्पवित्रं त्रिपुरघ्नभाषितं पठन्नरो विष्णुपरो महर्षे। विमुक्तपापो ह्युपशान्तमूर्तिः सम्पूज्यते देववरैः प्रसिद्धैः। श्रीविष्णुदेवार्पणमस्तु। नमस्तेस्तु जगन्नाथ देवदेव नमोऽस्तु ते। वासुदेव नमस्तेस्तु बहुरूप नमोऽस्तु ते। एकशृङ्ग नमस्तुभ्यां नमस्तुभ्यं वृषाकपे। श्रीनिवास नमस्तेस्तु नमस्ते भूतभावना। विश्वक्सेन नमस्तुभ्यां नारायण नमोऽस्तु ते। ध्रुवध्वज नमस्तेस्तु सत्यध्वज नमोऽस्तु ते। यज्ञध्वज नमस्तुभ्यां धर्मध्वज नमोऽस्तु ते। तालध्वज नमस्तेस्तु नमस्ते गरुडध्वज। वरेण्य विष्णो वैकुण्ठ नमस्ते पुरुषोत्तम। नमो जयन्त विजय जयानन्तापराजित। कृतावर्त महावर्त महादेव नमोऽस्तु ते। अनाद्याद्यन्तमध्यान्त नमस्ते पद्मजाप्रिय। पुरञ्जय नमस्तुभ्यं शत्रुञ्जय नमोऽस्तु ते। शुभञ्जय नमस्तेस्तु नमस्तेस्तु धनञ्जय। सृष्टिगर्भ नमस्तुभ्यं शुचिस्रवः पृथुस्रवः। नमो हिरण्यगर्भाय पद्मगर्भाय ते नमः। नमः कमलनेत्राय कालनेत्राय ते नमः। कालनाभ नमस्तुभ्यं महानाभ नमो नमः। वृष्टिमूल महामूल मूलावास नमोऽस्तु ते। धर्मावास जलावास श्रीनिवास नमोऽस्तु ते। धर्माध्यक्ष प्रजाध्यक्ष लोकाध्यक्ष नमो नमः। सेनाध्यक्ष नमस्तुभ्यं। कालाध्यक्ष नमोऽस्तु ते। गदाधर श्रुतिधर चक्रधारिन् श्रियोधर वनमालाधर हरे नमस्ते धरणीधर। अर्चिषेण महासेन नमस्तेस्तु पुरुष्टुत। बहुरूप महाकल्प नमस्ते कल्पनामुख। सर्वात्मन् सर्वग विभो विरिञ्चे श्वेतकेशव। नीलरक्त महानील अनिरुद्ध नमोऽस्तु ते। द्वादशात्मक कालात्मन् सामात्मन् परमात्मक। व्योमकात्मक सुब्रह्मन् भूतात्मक नमोऽस्तु ते। हरिकेश महाकेश गुडाकेश नमोऽस्तु ते। मुञ्जकेश हृषीकेश सर्वनाथ नमोऽस्तु ते। सूक्ष्मस्थूल महास्थूल महासूक्ष्मशुभङ्कर। श्वेतपीताम्बरधर नीलवास नमोऽस्तु ते। कुशेशय नमस्तेस्तु पद्मेक्षय जलेशय। गोविन्दप्रीतिकर्ता च हंसपीताम्बरप्रिय। अधोक्षज नमस्तुभ्यां क्षीरध्वज जनार्दन। वामनाय नमस्तेस्तु नमस्ते मधुसूदन। सहस्रशीर्षाय नमो ब्रह्मशीर्षाय ते नमः। नमः सहस्रनेत्राय सोमसूर्यानलेक्षण। नमश्चाथर्वशिरसे महाशीर्षाय ते नमः। नमस्ते धर्मनेत्राय महानेत्राय ते नमः। नमः सहस्रपादाय सहस्रभुजमन्यवे। नमो यज्ञवराहाय महारूपाय ते नमः। नमस्ते विश्वदेवाय विश्वात्मन् विश्वसंभव। विश्वरूप नमस्तेस्तु त्वत्तो विश्वमभूदिदां। न्यग्रोधस्त्वं महाशाखस्त्वं मूलकुसुमार्चितः। स्कन्धपत्राङ्कुरलता पल्लवाय नमोऽस्तु ते। मूलं ते ब्राह्मणा ब्रह्मन् स्कन्धस्ते क्षत्रियाः प्रभो। वैश्याः शाखादलं शूद्रा वनस्पते नमोऽस्तु ते। ब्राह्मणाः साग्नयो वक्राः दोर्दण्डाः सायुधा नृपाः। पार्श्वाद्विशश्चोरुयुगात् जाताः शूद्राश्च पादतः। नेत्राद्भानुरभूत्तुभ्यां पद्भ्यां भूः श्रोत्रयोर्दिशः। नाभ्याह्यभूदन्तरिक्षं शशाङ्को मनसस्तव। प्राणाद्वायुः समभवत् कामाद्ब्रह्म पितामहः। क्रोधात्त्रिनयनो रुद्रः शीर्ष्णोर्द्योः समवर्तत। इन्द्राग्निवदनात्तुभ्यां पशवो मलसंभवाः। ओषध्यो रोमसम्भूता विराजस्त्वं नमोऽस्तु ते। पुष्पहास नमस्तेस्तु महाहास नमोऽस्तु ते। ओंकारस्त्वं वषट्कारो। वौषटं त्वं च स्वधा सुधा। स्वाहाकार नमस्तुभ्यं हन्तकार नमोऽस्तु ते। सर्वाकार निराकार वेदाकार नमोऽस्तु ते। त्वं हि वेदमयो देवः सर्वदेवमयस्तथा सर्वतीर्थमयश्चैव सर्वयज्ञमयस्तथा। नमस्ते यज्ञपुरुष यज्ञभागभुजे नमः। नमः सहस्रधाराय शतधाराय ते नमः। भूर्भुवः स्वः स्वरूपाय गोदायामृतदायिने सुवर्णब्रह्मदात्रे च सर्वदात्रे च ते नमः। ब्रह्मेशाय नमस्तुभ्यां ब्रह्मदे ब्रह्मरूपधृक् परब्रह्म नमस्तेस्तु। शब्दब्रह्म नमोऽस्तु ते। विद्यास्त्वं विद्यरूपस्त्वं वेदनीयस्त्वमेव च बोद्धिस्त्वमपि बोध्यश्च बोधस्त्वं च नमोऽस्तु ते। होता होमश्च हव्यं च हूयमानश्च हव्यवाट् पाता पोता च पूतश्च पावनीयश्च ॐ नमः। हन्ता च हन्यमानश्च ह्रियमाणस्त्वमेव च हर्ता नेता च नीतिश्च पूज्योऽग्र्यो विश्वधार्यसि। सृक्स्रुवौ परधामासि कपालो लूखलोरणिः यज्ञपात्रारणेयस्त्वम् एकधा बहुधा त्रिधा। यज्ञस्त्वं यजमानस्त्वम् ईद्यस्त्वमसि याजकः ज्ञाता ज्ञेयस्तथा ज्ञानं ध्येयो ध्यातासि चेश्वरः। ध्यानयोगश्च योगी च गतिर्मोक्षो धृतिः सुखं योगाङ्गानि त्वमीशानः सर्वगस्त्वं नमोऽस्तु ते। ब्रह्मा होता तथोद्गाता सामयूपोऽथ दक्षिणा दीक्षा त्वं त्वं पुरोडासस्त्वं पशुः पशुवाह्यसि। गुह्यो धाता च परमः शिवो नारायणस्तथा महाजनो निर्यनः सहस्रार्केन्दुरूपवान्। द्वादशारोऽथ षण्णाभिस्त्रिव्यूहो द्वियुगस्तथा कालचक्रो भवानीशो नमस्ते पुरुषोत्तम। पराक्रमो विक्रमस्त्वं हयग्रीवो हरीश्वरः नरेश्वरोऽथ ब्रह्मेशः सूर्येशस्त्वं नमोऽस्तु ते। अश्ववक्रो महामेधाः शम्भुः शुक्रः प्रभञ्जनः मित्रावरुणमूर्तिस्त्वम् अमूर्तिरनघः परः। प्राग्वंशकायो भूतादिर्महाभूतोच्युतो द्विजः त्वमूर्ध्वकर्ता ऊर्ध्वश्च ऊर्ध्वरेता नमोऽस्तु ते। महापातकः त्वं च उपपातकः तथा अनीशः सर्वपापेभ्यस्त्वामहं शरणं गतः। इत्येतत्परमं स्तोत्रं सर्वपापप्रमोचनं। महेश्वरेण कथितां वाराणस्यां पुरा मुने। केशवस्याग्रतो गत्वा स्नात्वा तीर्थे सितोदके। उपशान्तस्तथा जातो रुद्रः पापवशात्ततः। एतत्पवित्रं त्रिपुरघ्नभासितं पठन्नरो विष्णुपरो महर्षे। विमुक्तपापो ह्युपशान्तमूर्तिः सम्पूज्यते देववरैः प्रसिद्धैः। श्रीविष्णुदेवार्पणमस्तु। नमस्तेस्तु जगन्नाथ देवदेव नमोऽस्तु ते। वासुदेव नमस्तेस्तु बहुरूप नमोऽस्तु ते। एकशृङ्ग नमस्तुभ्यां नमस्तुभ्यं वृषाकपे। श्रीनिवास नमस्तेस्तु नमस्ते भूतभावना। विश्वक्सेन नमस्तुभ्यं नारायण नमोऽस्तु ते। ध्रुवध्वज नमस्तेस्तु सत्यध्वज नमोऽस्तु ते। यज्ञध्वज नमस्तुभ्यं धर्मध्वज नमोऽस्तु ते। तालध्वज नमस्तेस्तु नमस्ते गरुडध्वज। वरेण्य विष्णो वैकुण्ठ नमस्ते पुरुषोत्तम। नमो जयन्त विजय जयानन्तापराजित। कृतावर्त महावर्त महादेव नमोऽस्तु ते। अनाद्याद्यन्तमध्यान्त नमस्ते पद्मजाप्रिय। पुरञ्जय नमस्तुभ्यं शत्रुञ्जय नमोऽस्तु ते। शुभञ्जय नमस्तेस्तु नमस्तेस्तु धनञ्जय। सृष्टिगर्भ नमस्तुभ्यं शुचिस्रवः पृथुस्रवः। नमो हिरण्यगर्भाय पद्मगर्भाय ते नमः। नमः कमलनेत्राय कालनेत्राय ते नमः। कालनाभ नमस्तुभ्यं महानाभ नमो नमः। वृष्टिमूल महामूल मूलावास नमोऽस्तु ते। धर्मावास जलावास श्रीनिवास नमोऽस्तु ते। धर्माध्यक्ष प्रजाध्यक्ष लोकाध्यक्ष नमो नमः। सेनाध्यक्ष नमस्तुभ्यं कालाध्यक्ष नमोऽस्तु ते। गदाधर श्रुतिधर चक्रधारिन् श्रियोधर। वनमालाधर हरे नमस्ते धरणीधर। अर्चिषेण महासेन नमस्तेस्तु पुरुष्टुत। बहुरूप महाकल्प नमस्ते कल्पनामुख। सर्वात्मन् सर्वग विभो विरिञ्चे श्वेतकेशव। नीलरक्त महानील अनिरुद्ध नमोऽस्तु ते। द्वादशात्मक कालात्मन् सामात्मन् परमात्मक। व्योमकात्मक सुब्रह्मन् भूतात्मक नमोऽस्तु ते। हरिकेश महाकेश गुडाकेश नमोऽस्तु ते। मुञ्जकेश हृषीकेश सर्वनाथ नमोऽस्तु ते। सूक्ष्मस्थूल महास्थूल महासूक्ष्मशुभङ्कर। श्वेतपीताम्बरधर नीलवास नमोऽस्तु ते। कुशेशय नमस्तेस्तु पद्मेक्षय जलेशय। गोविन्दप्रीतिकर्ता च हंसपीताम्बरप्रिय। अधोक्षज नमस्तुभ्यां क्षीरध्वज जनार्दन। वामनाय नमस्तेस्तु नमस्ते मधुसूदन। सहस्रशीर्षाय नमो ब्रह्मशीर्षाय ते नमः। नमः सहस्रनेत्राय सोमसूर्यानलेक्षण। नमश्चाथर्वशिरसे महाशीर्षाय ते नमः। नमस्ते धर्मनेत्राय महानेत्राय ते नमः। नमः सहस्रपादाय सहस्रभुजमन्यवे। नमो यज्ञवराहाय महारूपाय ते नमः। नमस्ते विश्वदेवाय विश्वात्मन् विश्वसंभव। विश्वरूप नमस्तेस्तु त्वत्तो विश्वमभूदिदां। न्यग्रोधस्त्वं महाशाखस्त्वं मूलकुसुमार्चितः। स्कन्धपत्राङ्कुरलता पल्लवाय नमोऽस्तु ते। मूलं ते ब्राह्मणा ब्रह्मन् स्कन्धस्ते क्षत्रियाः प्रभो। वैश्याः शाखादलं शूद्रा वनस्पते नमोऽस्तु ते। ब्राह्मणाः साग्नयो वक्राः दोर्दण्डाः सायुधा नृपाः। पार्श्वाद्विशश्चोरुयुगात् जाताः शूद्राश्च पादतः। नेत्राद्भानुरभूत्तुभ्यां पद्भ्यां भूः श्रोत्रयोर्दिशः। नाभ्याह्यभूदन्तरिक्षं शशाङ्को मनसस्तव। प्राणाद्वायुः समभवत् कामाद्ब्रह्म पितामहः। क्रोधात्त्रिनयनो रुद्रः शीर्ष्णोर्द्योः समवर्तत। इन्द्राग्निवदनात्तुभ्यां पशवो मलसंभवाः। ओषध्यो रोमसम्भूता विराजस्त्वं नमोऽस्तु ते। पुष्पहास नमस्तेस्तु महाहास नमोऽस्तु ते। ओंकारस्त्वं वषट्कारो वौषटं त्वं च स्वधा सुधा। स्वाहाकार नमस्तुभ्यां हन्तकार नमोऽस्तु ते। सर्वाकार निराकार वेदाकार नमोऽस्तु ते। त्वं हि वेदमयो देवः सर्वदेवमयस्तथा। सर्वतीर्थमयश्चैव सर्वयज्ञमयस्तथा। नमस्ते यज्ञपुरुष यज्ञभागभुजे नमः। नमः सहस्रधाराय शतधाराय ते नमः। भूर्भुवः स्वः स्वरूपाय गोदायामृतदायिने। सुवर्णब्रह्मदात्रे च सर्वदात्रे च ते नमः। ब्रह्मेशाय नमस्तुभ्यां ब्रह्मदे ब्रह्मरूपधृक्। परब्रह्म नमस्तेस्तु शब्दब्रह्म नमोऽस्तु ते। विद्यास्त्वं वेद्यरूपस्त्वं वेदनीयस्त्वमेव च बुद्धिस्त्वमपि बोध्यश्च बोधस्त्वं च नमोऽस्तु ते। होता होमश्च हव्यं च हूयमानश्च हव्यवाट् पाता पोता च पूतश्च पावनीयश्च ॐ नमः। हन्ता च हन्यमानश्च ह्रियमाणस्त्वमेव च हर्ता नेता च नीतिश्च पूज्योऽग्र्यो विश्वधार्यसि। सृक्स्रुवौ परधामासि कपालो लूखलोरणिः यज्ञपात्रारणेयस्त्वम् एकधा बहुधा त्रिधा। यज्ञस्त्वं यजमानस्त्वम् ईद्यस्त्वमसि याजकः ज्ञाता ज्ञेयस्तथा ज्ञानं ध्येयो ध्यातासि चेश्वरः। ध्यानयोगश्च योगी च गतिर्मोक्षो धृतिः सुखं योगाङ्गानि त्वमीशानः सर्वगस्त्वं नमोऽस्तु ते। ब्रह्मा होता तथोद्गाता सामयूपोऽथ दक्षिणा दीक्षा त्वं त्वं पुरोडासस्त्वं पशुः पशुवाह्यसि। गुह्यो धाता च परमः शिवो नारायणस्तथा महाजनो निर्यनः सहस्रार्केन्दुरूपवान् द्वादशारोऽथ षण्णाभिस्त्रिव्यूहो द्वियुगस्तथा कालचक्रो भवानीशो नमस्ते पुरुषोत्तम। पराक्रमो विक्रमस्त्वं हयग्रीवो हरीश्वरः नरेश्वरोऽथ ब्रह्मेशः सूर्येशस्त्वं नमोऽस्तु ते। अश्ववक्रो महामेधाः शम्भुः शुक्रः प्रभञ्जनः मित्रावरुणमूर्तिस्त्वम् अमूर्तिरनघः परः प्राग्वंशकायो भूतादिर्महाभूतोच्युतो द्विजः त्वमूर्ध्वकर्ता ऊर्ध्वश्च ऊर्ध्वरेता नमोऽस्तु ते। महापातकहा त्वं च उपपातकहा तथा अनीशः सर्वपापेभ्यस्त्वामहं शरणं गतः। इत्येतत्परमं स्तोत्रं सर्वपापप्रमोचनं महेश्वरेण कथितं वाराणस्यां पुरा मुने। केशवस्याग्रतो गत्वा स्नात्वा तीर्थे सितोदके उपशान्तस्तथा जातो रुद्रः पापवशात्ततः। एतत्पवित्रं त्रिपुरघ्नभाषितं पठन्नरो विष्णुपरो महर्षे विमुक्तपापो ह्युपशान्तमूर्तिः सम्पूज्यते देववरैः प्रसिद्धैः। श्रीविष्णुदेवार्पणमस्तु। नमस्तेस्तु जगन्नाथ देवदेव नमोऽस्तु ते। वासुदेव नमस्तेस्तु बहुरूप नमोऽस्तु ते। एकशृङ्ग नमस्तुभ्यां नमस्तुभ्यं वृषाकपे। श्रीनिवास नमस्तेस्तु नमस्ते भूतभावना। विश्वक्सेन नमस्तुभ्यं नारायण नमोऽस्तु ते। ध्रुवध्वज नमस्तेस्तु। सत्यध्वज नमोऽस्तु ते। यज्ञध्वज नमस्तुभ्यं धर्मध्वज नमोऽस्तु ते। तालध्वज नमस्तेस्तु नमस्ते गरुडध्वज। वरेण्य विष्णो वैकुण्ठ नमस्ते पुरुषोत्तम। नमो जयन्त विजय जयानन्तापराजित कृतावर्त महावर्त महादेव नमोऽस्तु ते। अनाद्याद्यन्तमध्यान्त नमस्ते पद्मजाप्रिय। पुरञ्जय नमस्तुभ्यं शत्रुञ्जय नमोऽस्तु ते। शुभञ्जय नमस्तेस्तु नमस्तेस्तु धनञ्जय। सृष्टिगर्भ नमस्तुभ्यं शुचिस्रवः पृथुस्रवः। नमो हिरण्यगर्भाय पद्मगर्भाय ते नमः। नमः कमलनेत्राय कालनेत्राय ते नमः। कालनाभ नमस्तुभ्यं महानाभ नमो नमः। वृष्टिमूल महामूल मूलावास नमोऽस्तु ते। धर्मावास जलावास श्रीनिवास नमोऽस्तु ते। धर्माध्यक्ष प्रजाध्यक्ष लोकाध्यक्ष नमो नमः। सेनाध्यक्ष नमस्तुभ्यं कालाध्यक्ष नमोऽस्तु ते। गदाधर श्रुतिधर चक्रधारिण श्रियोधर वनमालाधर हरे नमस्ते धरणीधर। अर्चिषेण महासेन नमस्तेस्तु पुरुष्टुत। बहुरूप महाकल्प नमस्ते कल्पनामुख। सर्वात्मन् सर्वग विभो विरिञ्चे श्वेतकेशव। नीलरक्त महानील अनिरुद्ध नमोऽस्तु ते। द्वादशात्मक कालात्मन् सामात्मन् परमात्मक व्योमकात्मक सुब्रह्मन् भूतात्मक नमोऽस्तु ते। हरिकेश महाकेश गुडाकेश नमोऽस्तु ते। मुञ्जकेश हृषीकेश सर्वनाथ नमोऽस्तु ते। सूक्ष्मस्थूल महास्थूल महासूक्ष्मशुभङ्कर श्वेतपीताम्बरधर नीलवास नमोऽस्तु ते। कुशेशय नमस्तेस्तु पद्मेक्षय जलेशय गोविन्दप्रीतिकर्ता च हंसपीताम्बरप्रिय। अधोक्षज नमस्तुभ्यं क्षीरध्वज जनार्दन। वामनाय नमस्तेस्तु नमस्ते मधुसूदन। सहस्रशीर्षाय नमो ब्रह्मशीर्षाय ते नमः। नमः सहस्रनेत्राय सोमसूर्यानलेक्षण। नमश्चाथर्वशिरसे महाशीर्षाय ते नमः। नमस्ते धर्मनेत्राय महानेत्राय ते नमः। नमः सहस्रपादाय सहस्रभुजमन्यवे। नमो यज्ञवराहाय महारूपाय ते नमः। नमस्ते विश्वदेवाय। विश्वात्मन् विश्वसम्भव। विश्वरूप नमस्तेस्तु त्वत्तो विश्वमभूदिदम्। न्यग्रोधस्त्वं महाशाखस्त्वं मूलकुसुमार्चितः। स्कन्धपत्राङ्कुरलता पल्लवाय नमोऽस्तु ते। मूलं ते ब्राह्मणा ब्रह्मन् स्कन्धस्ते क्षत्रियाः प्रभो। वैश्याः शाखादलं शूद्रा वनस्पते नमोऽस्तु ते। ब्राह्मणाः साग्नयो वक्राः दोर्दण्डाः सायुधा नृपाः। पार्श्वाद्विशश्चोरुयुगात् जाताः शूद्राश्च पादतः। नेत्राद्भानुरभूत्तुभ्यां पद्भ्यां भूः श्रोत्रयोर्दिशः। नाभ्याह्यभूदन्तरिक्षं शशाङ्को मनसस्तव। प्राणाद्वायुः समभवत् कामाद्ब्रह्म पितामहः। क्रोधात्त्रिनयनो रुद्रः शीर्ष्णोर्द्योः समवर्तत। इन्द्राग्निवदनात्तुभ्यां पशवो मलसम्भवाः। ओषध्यो रोमसम्भूता विराजस्त्वं नमोऽस्तु ते। पुष्पहास नमस्तेस्तु महाहास नमोऽस्तु ते। ओंकारस्त्वं वषट्कारो वौषटं त्वं च स्वधा सुधा। स्वाहाकार नमस्तुभ्यां हन्तकार नमोऽस्तु ते। सर्वाकार निराकार वेदाकार नमोऽस्तु ते। त्वं हि वेदमयो देवः सर्वदेवमयस्तथा। सर्वतीर्थमयश्चैव सर्वयज्ञमयस्तथा। नमस्ते यज्ञपुरुष यज्ञभागभुजे नमः। नमः सहस्रधाराय शतधाराय ते नमः। भूर्भुवः स्वः स्वरूपाय गोदायामृतदायिने। सुवर्णब्रह्मदात्रे च सर्वदात्रे च ते नमः। ब्रह्मेशाय नमस्तुभ्यां ब्रह्मदे ब्रह्मरूपधृक्। परब्रह्म नमस्तेस्तु शब्दब्रह्म नमोऽस्तु ते। विद्यास्त्वं वेद्यरूपस्त्वं वेदनीयस्त्वमेव च। बोद्धिस्त्वमपि बोध्यश्च बोधस्त्वं च नमोऽस्तु ते। होता होमश्च हव्यं च हूयमानश्च हव्यवाट्। पाता पोता च पूतश्च पावनीयश्च ॐ नमः। हन्ता च हन्यमानश्च ह्रियमाणस्त्वमेव च। हर्ता नेता च नीतिश्च पूज्योऽग्र्यो विश्वधार्यसि। सृक्स्रुवौ परधामासि कपालो लूखलोरणिः। यज्ञपात्रारणेयस्त्वम् एकधा बहुधा त्रिधा। यज्ञस्त्वं यजमानस्त्वं ईड्यस्त्वमसि याजकः। ज्ञाता ज्ञेयस्तथा ज्ञानं ध्येयो ध्यातासि चेश्वरः। ध्यानयोगश्च योगी च गतिर्मोक्षो धृतिः सुखं। योगाङ्गानि त्वमीशानः सर्वगस्त्वं नमोऽस्तु ते। ब्रह्मा होता तथोद्गाता सामयूपोऽथ दक्षिणा। दीक्षा त्वं त्वं पुरोडाशस्त्वं पशुः पशुवाह्यसि। गुह्यो धाता च परमः शिवो नारायणस्तथा। महाजनो निर्यनः सहस्रार्केन्दुरूपवान्। द्वादशारोऽथ षण्णाभिस्त्रिव्यूहो द्वियुगस्तथा। कालचक्रो भवानीशो नमस्ते पुरुषोत्तम। पराक्रमो विक्रमस्त्वं हयग्रीवो हरीश्वरः। नरेश्वरोऽथ ब्रह्मेशः सूर्येशस्त्वं नमोऽस्तु ते। अश्ववक्रो महामेधाः शम्भुः शुक्रः प्रभञ्जनः। मित्रावरुणमूर्तिस्त्वम् अमूर्तिरनघः परः। प्राग्वंशकायो भूतादिर्महाभूतोच्युतो द्विजः। त्वमूर्ध्वकर्ता ऊर्ध्वश्च ऊर्ध्वरेता नमोऽस्तु ते। महापातकः त्वं च उपपातकः तथा। अनीशः सर्वपापेभ्यस्त्वामहं शरणं गतः। इत्येतत्परमं स्तोत्रं सर्वपापप्रमोचनं महेश्वरेण कथितं वाराणस्यां पुरा मुने। केशवस्याग्रतो गत्वा स्नात्वा तीर्थे सितोदके। उपशान्तस्तथा जातो रुद्रः पापवशात्ततः। एतत्पवित्रं त्रिपुरघ्नभाषितं पठन्नरो विष्णुपरो महर्षे। विमुक्तपापो ह्युपशान्तमूर्तिः सम्पूज्यते देववरैः प्रसिद्धैः। श्रीविष्णुदेवार्पणमस्तु।